श्री शिवाय गुरवे नमः एष धर्मः सनातनः स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं ह्येकदन्तम् एक एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्वं महाबलं महाविघ्नहरं शम्भोः न मामिरुणमुक्तये कृष्णाम्बरं कृष्णवर्णं क्रिश्ना कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च न मामि रुणमुक्तये रक्ताम्बरं रक्तवर्णम् रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धा ोम होमधूमप्रियं देवम् नमामि ऋणमुक्तये फालनेत्रम् फालचन्द्रम् पासाङ्कुशधरं विभुम् चामरालङ्कृतम् देवम् नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रम् सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति ऋणविमोचन महागणपतिस्तोत्रम् श्री शिवाय गुरवे नमः एष धर्मः सनातनः